श्रेयसोक्तम् नमो नारायणाय नमः ॐ श्रीं हिरण्यवर्णां हरिणीं सुवर्णरजतश्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावह तां आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं विन्देयं गामस्वं पुरुषानहम् अश्वपूर्वामृधमत्याम् हस्तिनाथप्रबोधिनीम् श्रियम् देवीमुपह्वये श्रीर्मा देवी, देवी जुषताम् कांसो अस्मिताम् हिरण्यप्राकारमार्द्राम् ज्वलन्तीम् तृप्ताम् तर्पयन्तीम् पद्मे स्थिताम् पद्मवर्णाम् तानिहोपह्वये श्रियम् चन्द्राम् प्रभासाम् यशसाज्वलन्तीम् श्रियम् लोके देवजुष्ठामुदाराम् ताम् पद्मिनीमीम् शरणमहम् प्रबध्ये अलक्ष्मीर्मेनस्यताम् त्वाम् वृणे आदिच्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षो दडिल्वः तस्य फलानि तपसानुदन्तु मायान्तरायाश्च भाष्या अलक्ष्मीः उपैतु माम् देवसखः कीर्तिश्च मणिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमूर्धिम् दधातु मे क्षुप्तिपाशामलाम् ज्येष्ठा अलक्ष्मीर्नाशयाम्यहम् अभोतिमस च सर्वा निर्नुद मे गृहात् गन्धद्वाराम् दुराधर्षाम् नित्यपुष्टाम् करीषिणी ईश्वरीगुं सर्वभूतानां तामिहोपः पये श्रियम् श्री एर्मे भजतु अलक्ष्मी एर्मे नश्यतु मनसः काममाकोतिं वाचः सच्चमशीमहि पशूनाम् रूपमन्नस्य मयि श्रे यशः कर्दमेन प्रजाभूत मयि सम्भव श्रियं वासय मे कुले मातरं पद्ममालिनीम् आपस्रथन्तोऽस्तिज्ञानि चिक्ले तव समेऽ गृहे निचदेवीं मातरं श्रियं वासय मे कुले आर्द्रां पुष्करिणीं पुष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो ममावह आर्द्रां यक्करणीं यष्टिं पिङ्गलां पद्ममालिनी चन्द्राम् हिरण्मयीं लक्ष्मीम् जातवेदो ममावह ताम् आवह जातवेदो लक्ष्मीमनपगामिनीम् यस्याम् हिरण्यम् प्रभूतम् गावो दास्योस्वानुविन्देयम् पुरुषानहम् ॐ यस्य जयतो भो वाजुहुयादाज्यमन्वहम् श्रिहः पञ्चदशश्चञ्चा श्रीकामः सततम् जपेत् आनन्दः कर्धमश्चैव चिक्लेत इति विश्रुताः प्रषयस्तेऽत्र यः पुत्रा स्वयं देवताः पद्मानने पद्मवूरु पद्माक्षी पद्मसम्भवे त्वं वां भजस्व पद्माक्षी येन सौख्यं लभाम्यहम् अश्वदायि च गोदायि धनधायि महाधने धनम्ये जुशतां देवीम सर्वकामार्दसिद्धये पुत्रपौत्र धनं धान्यं अस्यस्वा जाविगोरधम प्रजानां भवसि माता आयुष्यमन्तं करोतुमां चंद्राभां लक्ष्मीमीषाणां सूर्याभां श्रीयमीश्वरीं चंद्रसूर्याग्नि सर्वाभां श्री महालक्ष्मीं धनमग्निर्धनं वायोः धनं सूर्यो धनं वसुः धनमिन्द्रो बृहस्पतिवर्णम् धनमश्रुते वैनतेयसोमं पिब सोमम् सोमं धनस्य सोमिनो मह्यं दधातु सोमिनी न क्रोधो न च मात्सर्यं न लोभो न शुभामतिः भवन्ति कृतपुण्यानाम् भक्ता श्रीसूकम जपेस्दा वर्षं तोते विभावि दिवो अभ्रस्य विज्युता रोहं तो सर्वीजान्यवब्रह्मषजि पद्मि पदिनी पद्मस्ते पद्मालिए पद्मलायताक्षी विश्व विष्णुमनोनुकूल रुत्दम मयि सन्निजस्व या सा पद्मासनस्ता विपुलकटितटी पद्मपत्रायताक्षी गम्भीरावर्तनाभिस्तनभरणनिता शुभ्रवस्त्रोत्तरीयाः लक्ष्मीर्दिव्यै गजेन्द्रैः मणिगणकचितैस्त्रापिता हेमकुम्भैः नित्यं सा पद्महस्ता मम वसति गृहे सर्वमाङ्गल्ययुक्ता ॐ या देवी सर्वभूतेषु शक्ति रूपेण संस्थिता नमस्तस्ते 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 नमो नमः या देवी सर्वभूतेषु वृत्ति रूपेण संस्थिता नमस्तस्ते, नमस्तस्ते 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 नमो नमः या देवी सर्वभूतेषु बुद्धि रूपेण संस्थिता <cryst�> नमस्तस्ते, नमस्तस्ते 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 नमो नमः या देवी सर्वभूतेषु लक्ष्मी रूपेण संस्थिता नमस्तस्ते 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 नमो नमः या देवी सर्वभूतेषु मातृ रूपेण संस्थिता नमस्तस्ते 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 नमो नमः श्रीमाता श्री महाराज्ञी राजराजेश्वरी देव्यै नमः ओम क्षेर लक्ष्मेर, लक्ष्मेर, लक्ष्मी क्षेर समुद्र राजतन श्रीरंग धामेश्वरी दासी भूत समस्त देव वनिता लोकैक दीपांकुरा श्री मन्मंद गडाक्ष लब्ध विभवत् ब्रह्मेन्द्र गंगाधरा त्वां त्रैलोक्य कुटुंबिनी सरसिजा वंदे मुकुंद प्रिया सिद्धलक्ष्मीर्मोक्षलक्ष्मीर्जयलक्ष्मी सरस्वती श्रीर्लक्ष्मीवरलक्ष्मीश्च प्रसन्ना मम सर्वदा पराङ्कुशोपाशमभीतिमुद्राङ्करैर्वहन्तीं कमलाहसनस्तां बालार्ककोटिप्रतिभां त्रिणेत्रां भजेऽहमम्बां जगदीश्वरीं तां सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्धसाधिके शरण्ये त्र्यम्बिके गौरी नारायणी नमोऽस्तु ते श्रीमहालक्ष्मीदेव्यै नमः